ॐ ॐ श्री आदित्या उचितस्वान् आवाहयामिहं जीवं जीव सर्वगतं विभो पञ्चधावस्थितं देहे पञ्चधावस्थितं सदा बाहुलेन च भावेन बाहुलेन व्यवस्थया मण्डले स्थितश्चता भविष्याद्य नमस्तुते भविष्याद्य नमस्तुते। ॐ ॐ राहु महागृहदेवताभ्यो नमः। माभयागत्रागच्छ राहु महागृहदेवताय साधिपत्यादेवताभ्यः अत्रागच्छ इह तिष्ठ अत्रारभं कुरु। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताभ्यो तथा अर्घ्यं स्वाहा। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताय तथा गन्धो नमः। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताय तथा पुष्पाणि भूषितः। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताय तथा धूपं स्वाहा। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताय तथा दीपं स्वाहा। नैवेद्यसंस्कारः तीक्षणं वृक्षणं दैवः कारणं चापबन्धनः हेतुमुद्रा महामुद्रा मूर्तिमूर्तयः। ॐ भ्रां भ्रीं भ्रों सः राहु महागृहदेवताय साधिपत्यादेवताय तथा नैवेद्यं स्वाहा। नैवेद्यपरिपूर्णम् आचमनीयं स्वाहा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदनाय स्वाहा, समानाय स्वाहा। प्रमुखं नमः। प्रमुखं च स्वाचमनीयं स्वधा। हस्ते पुष्पाञ्जलिं गृहीत्वा ॐ नीलाम्बरा नीलपर्णाङ्गिरटे कराळवक्त्रा करावळीशूली चतुर्भुजा चर्माधराश्च राहु सिंहासनस्थो वरदो पुनम्यहं। राहु महागृहदेवताभ्यो साधिपत्यादेवताभ्यो तथा विभागं पूजामुद्रुपाचुर्गतः पुष्पाञ्जलिमौषट हस्ते कुशेषस्ता। आवाहयामिहं जीवं जीव सर्वगतं विभो पञ्चधावस्थं देहे पञ्चधावस्थं सदा वारुणे च भावेन वारुणेन व्यवस्थया मण्डले स्थितश्चता परिष्याद्य नमस्तुते परिष्याद्य नमस्तुते। ॐ केतु महागृहदेवताभ्यो नमः। ॐ केतु महागृहदेवताभ्यो नमः। केतु कर्णमाङ्गवे यशामत्यापशेषा समुसविर्धायथाः। केतु महागृहदेवताभ्यो साधिपत्यादेवताभ्यो अत्रागच्छ इह तिष्ठ अत्राभयं कुरु। ॐ केतु महागृहदेवताभ्यो नमः। ॐ श्रां श्रीं श्रों सः केतु महागृहदेवताय साधिपत्यादेवताभ्यो तथा अर्घ्यं स्वाहा। ॐ श्रां श्रीं श्रों सः केतु महागृहदेवताय साधिपत्यादेवताय तथा गन्धो नमः। ॐ श्रां श्रीं श्रों सः केतु महागृहदेवताय साधिपत्याधिपताय तथा धूपं स्वाहा। ॐ श्रां श्रीं श्रों सः केतुमहाग्रहदेवताय साधिपत्याधिपताय तथा दीपं स्वाहा। नैवेद्यसंस्कारः दीक्षणं तैव तारणं च उपगुण्ठनः धेनुमुद्रा महामुद्रा मूर्तिमूर्तयः। ॐ श्रां श्रीं श्रों सः केतुमहाग्रहदेवताय साधिपत्याधिपताय तथा नैवेद्यं स्वाहा। नैवेद्यपरिमुदाचमनीं स्वाहा। प्राणय स्वाहा, अपनय स्वाहा, व्यानय स्वाहा, उदनय स्वाहा, समनय स्वाहा। कुम्भं नमः कुम्भन्देशो आचमनीयं स्वधा। अतः हस्ते पुष्पाञ्जलि गृहीत्वा ॐ केतुमहाग्रहदेवताभ्यो नमः। धूम्रकेतो पितामहो वरदा गदाभुदा ध्रुवासनाद्रौ विकृताननश्च किरीटिचौरादिभूषिता हिताङ्गो श्वेताङ्गमा केतुसणा प्रशान्तः। ॐ केतुमहाग्रहदेवताभ्यो साधिपत्याधिपताभ्यो पूजात्मदुर्वाचोद्रहत पुष्पाञ्जलिभूषत। ततः गणपति पञ्चदेवता पञ्चरूपगणपताभ्यो नमः। ॐ गणपत्यात्मदुर्वाचोद्रागच्छ।